ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। संकटनाशक गणेश स्तोत्रम्। प्रणम्य शिरसां देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुष्कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तदाष्टमं नवमं फालचन्द्रं च दशमन्तु विनायकम् एकादशं गणपतिं द्वादशन्तु गजानना द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो सर्वसिद्धिकरं प्रभो।